सार्वात्म्यं ब्रह्मज्ञानप्रयुक्तमेव इति वक्तव्यं। तत्र एवञ्च सार्वात्म्येन स्तुतिः इष्टकानां स्तुतिः कृता वर्तते। तत्र ब्रह्मज्ञानप्रशंसा अनेन मन्त्रेण क्रियते। स्तयस्सतीः तावु मे पुंसाहुः पश्य दक्षण्वान्न विचेतदन्धः कविर्यः पुत्रस्य इमाचिकेता। अत्र लोके यः स्त्रीपुरुषविभागः वर्तते, एवम् अन्धानन्धविभागः यः वर्तते, एवं पितापुत्रविभागः इत्युक्तौ ज्येष्ठ कनिष्ठव्यवहारः श्रेष्ठकनिष्ठव्यवहारः यः वर्तते स सर्वोऽपि ब्रह्मज्ञानकृतः विपरीत एव भवति इत्येतत् प्रशंस्यते। अत्र नाम ब्रह्मज्ञानेन सः भावः विपरीतः एव भवति। नाम स्त्रियोऽपि पुंरूपा भवितुमर्हन्ति, एवम् अन्धोऽपि अनन्धो भवितुमर्हति, एवम् अनन्धोऽपि अन्धो भवितुमर्हति, एवं पितापि पुत्रो भवितुमर्हति, पुत्रोऽपि पिता भवितुमर्हति। एवं रीत्या विपरीत एव निर्णयो भवति इत्येवं ब्रह्मज्ञानप्रशंसार्थम् अत्र उपपाद्यते। तत्र विपरीत एव भवितुमर्हति इति ब्रह्मज्ञानकृतः तदृश्य ब्रह्मज्ञान सत्त्वे तर्हि ब्रह्मज्ञानिनः पुरुषे पुरुषदृष्टिः भवति। लोके विद्यमानः यः स्त्रीपुरुषविभागः सः यदि ब्रह्मज्ञानं वर्तते चेत् तर्हि विपरीतः भवति। नाम अज्ञः स्वज्ञो भवति, अज्ञः सुज्ञः भवति, सुज्ञोऽपि अज्ञः भवति ब्रह्मज्ञानेन। एवं रीत्या यस्य मतं तस्य मतं मतं यस्य स वेदः इतिवत् विपरीतः यस्य अमतं तस्य मतम् इति नाम लोके स्त्रियः लोकदृष्ट्या याः स्त्रियः वर्तन्ते ज्ञानदृष्ट्या ते पुंसः इति ब्रह्मज्ञानवत्ते ताः पुंस्त्वेनैव व्यवहर्तव्याः। ये पुमांसः वर्तन्ते ते ब्रह्मज्ञानरहिताः सन्तः स्त्रीत्वेन व्यवहर्तव्याः इत्येवं विपरीत एव वर्तते। ज्ञानदृष्ट्या अयं विभागः एव न भवति खलु। ज्ञानदृष्ट्या अतएव लौकिको यो विभागः अतएव विपरीतः इत्युक्ते विपरीतभावोऽपि नास्ति खलु तस्य। आचार्याः लोकदृष्ट्या एवं तावत्पर्यन्तम् अन्तु मूढः इति वा विद्वान् इति वा कश्चन सामान्यः इति वा इत्येवरूपेण व्यवहृतो भवति। यदा ज्ञानी सम्पन्नः तदानीं न मूढः साक्षात् ब्रह्म सत्यं रूपेण उत्तमानुभवभेदः न कल्प्यते। लोके यः अधमस्य उत्तमत्वं आचार्याः लोके उत्तमाधमभावः यः लौकिकः वर्तते तद्विपरीतैव ब्रह्मज्ञानकृतः उत्तमाधमभागः। वस्तुतः ज्ञानी एवं वदति वा इति नार्थः ब्रह्मज्ञानप्रशंसार्थं सर्वस्यापि तद्रूपत्वमेव खलु। इदानीं एवं रीत्या यथा शालावर्गेभ्यः प्रायच्छम् इन्द्रो घोरं कर्म कृतवतोपि न दोषः। ब्रह्मज्ञानप्रशंसा एवमेव उत्तमः इति यः मन्यते सोऽपि अधमो भवति ब्रह्मज्ञानराहित्ये, यः अधमः इति स्वीक्रियते सोऽपि उत्तमो भवति ब्रह्मज्ञानवत्त्वे इत्यत्र एवं रीत्या प्रशंस्यते, ब्रह्मज्ञानं प्रशंस्यते। एवञ्च वस्तुतः विद्वद्दृष्टिः एवं वर्तते वा इति नार्थः भेदभावेन तात्पर्येण ब्रह्मज्ञानप्रशंसायां तात्पर्यं तत्र इयं स्त्री इति कृत्वा निन्दा न कर्तव्या। इयं स्त्री इति कृत्वा दृष्टिः अथवा पुरुषापेक्षया इयं न्यूना इति न्यूनताभावः नास्ति। यः लोके न्यूनाधमभावः यः वर्तते तद्विपरीत एव ब्रह्मज्ञानकृतः उत्तमाधमभावः। विपरीत एव इत्युक्ते किञ्चित् कश्चन क्लेशः विपरीत एव भवति। किमर्थं क्लेशः भवति? स्त्रीदृष्टिः किमर्थमुच्यते? तत्र विभागः तत्र उत्तमत्वं किं प्रयुक्तं? ब्रह्मज्ञानप्रयुक्तम् उत्तमत्वं। तद् ब्रह्मज्ञानप्रयुक्तम् उत्तमत्वं स्त्रियः अस्ति इति उच्यते। सर्वे सति स्त्री उपलक्षणं तत्र ज्ञानिनः ते उत्तमाः, तत्र ज्ञानिनः
उत्तमः इत्येव तत्र तदर्थम् अधमत्वेन निश्चिताः केचन स्वीक्रियन्ते, उत्तमत्वेन निश्चिताः केचन स्वीक्रियन्ते। तत् स्वीकृत्य इदानीं यः उत्तमाधमभावः लौकिकः वर्तते तदपेक्षया विपरीत एव भवति। तत्र विपरीत एव इति खलु वक्तव्यं। तत्र स्त्रियः सती तावु मे पुंस आहुः इति वर्तते। स्त्रियः इत्युक्तौ सामान्यतः लोके या प्रसिद्धाः स्त्रियः इति उपलक्षणं। स्त्रियः इति उपलक्षणम् इत्युक्तौ विदुरादयः स्वीक्रियन्तां। विदुरादयः न्यूनजात्यापन्नाः ये वर्तन्ते ते यदि स्वीक्रियन्ते चेत् तर्हि तावु मे पुंस आहुः स्त्रियः सतीः। सतीः इत्युक्तमस्ति। सतीः इत्यस्य कः अर्थः इत्युक्तौ सद्विद्यासम्पन्नाः इत्यर्थः। गुरुकटाक्षवशात् ये ब्रह्म सदैव सौम्येदमग्रासी इत्यादिना या ब्रह्मविद्या प्रस्तुता वर्तते तां ब्रह्मविद्यां गुरुकटाक्षेण याः आसादितवन्तः प्राप्तवन्तः ताः अत्र स्वीक्रियन्ते। ताः स्त्रियो वा भवन्तु अथवा अन्याः प्रजाः इति स्वीक्रियन्तां। तत्र न्यूनतया ये परिदृश्यन्ते तादृश्यः प्रजाः तावु मे पुंस आहुः। ताः सर्वापि पुंस्त्वेन रूपेण अत्र तत्र उपलक्ष्यन्ते। यतोहि सतीः इति विशेषणबलात् सती यासां स्त्रीणां गुरुकटाक्षो स्यात् ज्ञानं जातं गार्ग्यादीनां ज्ञानसम्पन्नानां तत्र पुंस्त्वमपि कथम् इत्यपि वक्तव्यं। तत्र पुंस्त्वमपि कथं भवति इत्युक्तौ तत्र रूपेण ते पुंस्त्वरूपाः नैव भवितुमर्हन्ति अथवा रूपेण ते स्त्रीरूपा न भवन्ति इत्यपि नैव वक्तुं शक्यते। तत्र स्त्रीचिह्नान्येव भवन्ति एवं तत्तच्चिह्नान्येव भवन्ति। परन्तु पुरुषोचितस्य ज्ञानस्य तासु सत्त्वात् पुंस्त्वेन ते व्यवह्रियन्ते, पुंस्त्वेन ते उपचर्यन्ते। तावदेव उपचर्यन्ते इत्युक्तौ श्रेष्ठत्वेन उपचर्यन्ते इत्यर्थः। तावु मे पुंस आहुः। एवमेव पश्य दक्षिण्वान् विचेतदन्धः। किञ्च अयमर्थो वर्णनीयो भवति। याः स्त्रियः सतीः ताः पुंसः इत्युक्तौ याः ये पुमांसः वर्तन्ते विज्ञानरहिताः ते केशश्मश्रुवादिभिः पुरुषलक्षणैः उपेतापि विज्ञानाभावे स्त्रिय एव इत्येवमर्थः विपरीततया वक्तव्यो भवति वक्तुं शक्यते। एवमर्थः किमर्थं वर्ण्यते? स्त्रियस्थितिः इत्यत्र तावत् एकमेव वाक्यं वर्तते, परन्तु ये विपरीताः वर्तन्ते ते तु स्त्रीरूपाणि कथमुच्यते इत्युक्तौ पश्य दक्षण्वान् विचेतदन्धः इत्यनुसारेण तथा अर्थः वर्ण्यते। यतोहि पश्यन्नपि अक्षण्वान् चक्षुरादियुक्तः वर्तते, सः पश्यत्यपि अंध एव विज्ञानराहित्ये विवेकशून्यत्वे सः अंध एव भवति। पश्यन् एवं वर्तते। तत्र विज्ञानस्वामिपादैः विशेषतः एवं दर्शनकालेपि दर्शनं न करोति इत्यत्र पश्यन्नपि न पश्यति पश्यन्मै न पश्यति शृण्वं न शृणोति। अविद्वांसमाहार्थं भाष्य पूरयति। अविद्वांसमाहार्थं यस्तु विद्वान् एकस्यैव तथा अर्थस्फूर्तिर्भवति अर्थज्ञानप्रशंसार्थं एवमेव प्रकृते कवि तत्र किमस्ति पश्य दक्षण्वान् विचेतदन्धः इति वर्तते। अक्षण्वानो चक्षुरादीन्द्रिययुक्तः सन् पश्यत्यपि सः अन्ध एव विवेकविज्ञानहीनत्वात् स्वात्मत्वेन भूतानाम् अपरिज्ञानात् इत्युक्तौ विवेकराहित्यात् इत्यर्थः। तत्रापि विद्यारण्यस्वामिपादैः स्वात्मत्वेन भूतानि यः विजानाति इति अस्ति। स्वात्मत्वेन भूतानि जानाति सः विवेकी कथं भवति? इदानीम् अज्ञानिनः ये सन्ति ते खलु स्वात्मत्वेन भूतानि जानन्ति। भूतानि शरीराणि स्वात्मत्वेन के जानन्ति इत्युक्तौ अज्ञाः जानन्ति। शरीरम् अहं मम अभिमानः शरीरे कस्य भवति? अज्ञानिनः खलु भवति। परन्तु ते विवेकिनः इति ते वदन्ति स्वात्मत्वेन ये भूतानि जानन्ति ते विवेकेन स्वात्मत्वेन ये भूतानि जानन्ति इति आचार्याः लिखन्ति।
परन्तु तस्य अर्थः एवं वर्णनीयः भवति स्वात्मव्यतिरिक्तत्वेन न सन्ति इति ये न जानन्ति ये जानन्ति स्वात्मव्यतिरिक्तानि न सन्ति इति स्वात्मत्वेन इत्यस्य अयमर्थः वर्णनीयः आत्मवत् सर्वभूतानि यः पश्यति इत्युक्ते सर्वभूतानि आत्मवत् पश्यति स्वात्मत्वेन पश्यन्ति आत्मव्यतिरिक्तत्वेन न पश्यति इत्यर्थः वर्णनीयः स्वात्मत्वेन पश्यति इत्युक्तौ वयमपि स्वात्मत्वेन पश्यामः एव इत्युक्तौ अज्ञान अवस्थायाम् अहं मम शरीरम् अहं मनुष्यः इति स्वात्मत्वेनैव वयं व्यवहरामः खलु तस्मात् परन्तु ज्ञान विवेकेन अयमेव व्यवहारः इत्युक्तौ तस्य कश्चन भेदो वर्णनीयः किन्तु स्वात्मत्वेन इत्यस्य स्वात्मव्यतिरिक्ततया सद्भावं यः आत्मव्यतिरिक्तदेहेन्द्रियादिभावं नास्ति इत्युक्तौ आत्मव्यतिरिक्ततया सत्त्वं देहादीनां नास्ति इत्यर्थो वर्णनीयः भवति एवं रीत्या यः जानाति स एव जानाति अन्यः चक्षुष्मानपि सन् नैव जानाति इत्युक्तत्वात् पूर्वम् एवम् अर्थः स्वीकर्तव्यो भवति पुमानपि सन् विवेक तत्र पुरुषोचितज्ञानाभावे स्त्रीरूप एव भवति इति पुरुषोचितज्ञानपदेन चाक्षुषादिज्ञानानि स्वस्वरूपज्ञानमेव यः स्वस्वरूपज्ञो वर्तते सः अन्धोऽपि सन् पश्यत्येव पश्यति तत्र पश्यदक्षण्वान् विचेतदन्धः इति वर्तते तत्र अक्षण्वान् इत्यस्य शब्दस्य अक्षिमान् इत्यर्थो वर्तते परन्तु अनगादेशः छान्दसः भवति इति कृत्वा अक्षण्वान् इत्येव वर्तते अक्षिमान् इत्यर्थः चक्षुष्मान् इत्यर्थः चक्षुष्मान् एवं चक्षुष्मान् न पश्यत् अत्र अन्योपि अर्थः वर्तते पश्यतु अक्षण्वान् पश्यतु नाम तथापि सः न पश्यत्येव पश्यति इति प्रथमपक्षे शत्रन्तम् इदानीं पश्यतु इति पश्यतु एवं शत्रन्तमपि तत्र लिङ्गव्यत्ययः छान्दसः अन्धः पश्यत् इति वर्तते पश्यन्नपि प्रथमव्याख्या पश्यतु इति नाम पश्यतु नाम इत्यर्थः सः पश्यतु नाम तथापि सः न विचिकेत इत्युक्तौ विवेकतया स्वात्मत्वेन भूतानि न जानात्येव कृतज्ञाने धातोः विचिकेत इति रूपं भवति न विचिकेत छान्दसः लिट् प्रयोगः पश्यदक्षण्वान् न विचेतदन्धः न विचेतदन्धः न विचेततु चिति एवं चितिसंज्ञाने धातोः एवं न विचेततु इति एवम् अस्ति विचेतदन्धः कविरीयः पुत्रस्य इमाचिकेता इति वर्तते एवं लौकिकः यः अन्धानन्दविभागः सः विपरीत एव भवति ज्ञानमहिम्ना इति उक्तं पूर्वम् एवं पितापुत्रभावोऽपि ज्ञानमहिम्ना विपरीतो भवति इत्यत्र उदाहरणतया उच्यते कविरीयः पुत्रस्य इमाचिकेता यः पिता स्वात्मत्वेन भूतानि न जानाति पुत्रस्तु शास्त्रदृष्ट्या स्वात्मत्वेन जानाति भूतानि स्वात्मत्वेन जानाति सः इमाचिकेता इत्युक्तौ इमानि भूतानि स्वात्मत्वेन जानाति सः पुत्रः ताभिजानात् इत्युक्तौ स्वात्मत्वेन विज्ञातवान् इति कृत्वा विज्ञातवान् इति कृत्वा एवं कविः इत्युक्तौ शास्त्रद्रष्टा इत्युक्तौ शास्त्रदृष्ट्या यः स्वात्मत्वेन ज्ञानी वर्तते सः कविशब्देन उच्यते कविः पुत्रः सः इमाचिकेता इत्युक्तौ इमानि भूतानि आत्मत्वेन जानाति इत्यर्थः तादृशः पुत्रः यः ताः विजानातु ता विजानाति ता इत्युक्तौ तानि इमानि भूतानि विजानातु आत्मत्वेन जानाति सः पुत्रः सवितुः उत्पादकस्य स्वोत्पादकस्य जनयितुः सकाशादपि सवितुः पिता इत्युक्तौ पालकः तस्यापि रक्षिता भवति इत्युक्तौ तत्र विज्ञानवत्वेन पालनकर्तृत्वं खलु पितृत्वं तत्र पालनं तावत् विज्ञानेन पालयितृत्वम् अस्य वर्तते इति कृत्वा पुत्रस्य पितृत्वं भवति ज्ञानी पुत्रः स्वपितुः अपि पालकः भवति विज्ञानद्वारा पालनसमर्थः इति कृत्वा एवं भवति एवञ्च यस्ताविजानात् स पितुः पिता एवम् अत्र अन्यापि व्याख्या भवति यस्ताविजानात् सः वितुः
पिता असत् सत् इति वा पिता सत् भवति इत्यर्थः पिता असत् इति वा अर्थः नाम यः ता विजानाति यः पुत्रः ता भूतानि आत्मत्वेन जानाति सः पुत्रः यः इति वर्तते कृत्वा सः इति आवश्यकं वितुः इत्यत्र पकारस्थाने वर्णव्यत्ययः छान्दसः पितुः पितुरपि सकाशात् पितुरपि पिता भवति श्रेष्ठो भवति पितुः पिता असत् इत्युक्तौ भवतु तत्र लेट् भवेत् इत्यर्थः यस्ताभिजानात् सवितुः पिता सत् सवितुः इति पूर्वं व्याख्यानमस्ति उत्पादकस्यापि इत्यर्थः यस्ताभिजानात् सवितुः पिता सत् इति वर्तते एवं सम्पूर्णस्य मन्त्रस्य अन्यापि एका व्याख्या वक्तव्या भवति स्त्रियस्सतीः तावु मे पुंसाहुः इत्युक्तौ मत्प्रसादेन इत्युक्तौ आत्मप्रसादेन ब्रह्मप्रसादेन आत्मप्रसादेनैव न्यूनभावापन्नाः लौकिकदृष्ट्या ये वर्तन्ते ते मत्प्रसादेनैव उन्नता भवन्ति आत्मविज्ञानेन एवं अन्धोपि अनन्धोपि अन्धो भवति मत्प्रसाद अभावे इति एकेव अर्थः सम्पूर्णमपि तत्र पूर्वं तावत् भिन्नभिन्नतया अर्थः वर्णितः स्त्रियः एवं पुरुषाः भवन्ति एवं पुरुषः स्त्रियो भवन्ति एवं लौकिकः अन्धान्धविभागः एवं रीत्या त्रयं स्वीकृतमासीत् इदानीम् एक एव अर्थः वर्ण्यते मत्प्रसादात् स्त्रियोपि तत्र विज्ञानसम्पन्नाः सन्तः सत्यः पुंसः इति व्यवह्रियन्ते एवं पुमांसः इति व्यवह्रियन्ते अनन्तरं तावत् अनन्धोपि अन्धः इति व्यवह्रियते मत्प्रसाद अभावे एवञ्च मत्प्रसादराहित्ये मच्चरितान्यपि सः न जानाति मत्प्रसादेन मच्चरितानि जानन्ति मत्प्रसादेन मच्चरितानि न जानन्ति तत्र चक्षुरादि इन्द्रिययुक्तापि मत्प्रसादराहित्ये मदीयचरितानि नैव ज्ञातुं प्रभवन्ति तर्हि कः जानाति कविः यः सः मदीयचरितानि जानाति कविः इत्युक्तौ कान्तदिशि श्रेष्ठः यः किं सर्वत्र परमात्मभावं यः जानाति सः तादृशः मत्प्रसादेन जानाति तादृशः यः वर्तते कविः सः सर्वस्यापि अपेक्षया उत्पादकस्यापि अपेक्षया श्रेष्ठः इति एके सम्पूर्णस्य मन्त्रस्य एक एव अर्थः इति संक्षेपतः मया अर्थः वर्णितः इतोपि विस्तृतया वर्णयितुं शक्यते एवं कर्मकाण्डे इमे मन्त्राः पठिताः एवं अभीष्टकः एवं रूपष्टकः अभीष्टकः इति एवं तासु एतादृश तासां स्तुतिर्वा इत्युक्तौ अपूर्वमा इष्टकः सर्वं ब्रह्म इत्युक्तौ तासु एते सार्वात्म्यं न भवति खलु इष्टकानां सार्वात्म्यं न भवति खलु ब्रह्मणः सार्वात्म्यं वर्तते इष्टकानां सार्वात्म्यं नास्ति ब्रह्मदानं मध्ये सार्वात्म्यम् आगच्छति वा न भवति इदानीं विद्यमानं भवेत् ब्रह्मणि इष्टकासु इष्टकासु नास्ति एवं वर्तन्ते क्रियते परन्तु तत्र आचार्यैः इत्युक्तौ वस्तुतः अत्र इष्टकावाचकपदं किमपि नास्ति शास्त्रीवर्यः प्रायशः क्रियानुसारेण तन्मन्त्रेषु तादृश देवता गुणगणनं चेदपि अविश्वकर्मणो ये मन्त्राः इतोपि अन्यत्रापि मन्त्राः कर्मकाण्डमध्ये यथा अश्वमेधयागप्रकरणे यागप्रकरणं कर्मकाण्डविषयः तत्र मध्ये किद्विश्वदासीत्पूर्वजित् इत्यादिना ब्रह्मोद्यम् एवं तथा पठितं तेन कर्मकथनेन तादृशकर्मणः अतिशयत्वसम्पादनम् अध्ययनसम्पादनं भवति इति बुद्ध्या तद्रूपेण स्तुतिः इत्यर्थः अथवा विधिया करोति उपनिषदादत्येव वीर्यवत्तरं भवति इति श्रुतिम् आधारीकृत्य तत्र तु अत्यन्त एतादृशस्तुत्या
ताः स्तुताः इष्टकाः अत्यन्तफलप्रदाः भविष्यन्ति इत्यर्थः। यस्य तादृशं ज्ञानं यस्य यस्तु एतादृशज्ञानमस्ति तादृशज्ञानेन स्तुताः इष्टकाः अवश्यं विशिष्टफलभाजो भविष्यन्ति इत्यर्थः। विशिष्टफलभाजो भविष्यन्ति इति तत्र मया एवं चिन्त्यते तदेव आदौ उक्तं कर्मकाण्डस्य समाप्तिस्तावत् ज्ञाने फलसमाप्तिः वक्तव्या सिद्धान्तस्य एव। अतः मध्ये मध्ये अनेन स्मरणेन किं जायते इत्युक्तौ तत्र फलपर्यन्तम् इत्युक्तौ यज्ञेन विविदिशन्ति इत्यस्य इदानीं भोः यज्ञयागादीन् अनुष्ठातारः सर्वेपि कर्मेत्युक्ते एतादृशमेवेति न जानन्ति। कर्म अनुष्ठानानन्तरं भवतां प्राप्यस्थानं तदेव वर्तते तद्विषयं जानन्ति मध्ये मध्ये ज्ञापयतीव दृश्यते इति मम भाति वक्तव्यं। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तत्र इष्टकानां स्तुतिः इत्येव अस्ति परन्तु अत्रापि अन्यत्रापि एवमेव अस्ति रूपेण स्तोतुं परमात्मनः सार्वार्थ्यम् उच्यते। एवं परमात्मरूपाः सन्ति अन्ते तावदेव आरोपेणैव स्तूयते वस्तुतः अत्र इष्टकानां निर्देशो नास्ति ध्यानेनैव केवल ध्यानेनैव एवम् इष्टकाः वस्तुतः आरुणिकेतकचयने अनेके मन्त्राः एवमेव दृश्यन्ते यत्र इष्टकानां निर्देशेव नास्ति। परन्तु धतं विदाथयेदं यजानामि अन्नस्मान्तरं भवाति तत्र होममन्त्राः सः अन्यः विषयः। होममन्त्राणां तावत् ते तु करणमन्त्राः भवन्ति। करणमन्त्राणाम् अदृष्टविधेयापि एवं वर्तते। पूर्वम् उक्तं किल एवं कर्मकाण्डे प्रवृत्ताः पुरुषाः कर्मपारम्यं विना ज्ञानपारम्यं दर्शयितुम् इदं भवति। एतादृश ब्रह्मबुद्ध्या एतानि अङ्गानि अनुष्ठाय यज्ञेन विविदिशन्ति अथवा अन्यदपि गुरुपादैः उक्तमस्ति भवति प्राप्त्युपायः अन्योपि विशेषः प्राप्त्युपायः भवति। आचार्यः अहमेव अन्योपि विशेषः गुरुवर्यैरुपपादितः वर्तते सोऽपि ग्राह्यः भवति। तत्र वस्तुतः कर्मफलमेव अपेक्षते मया ज्ञानं नापेक्षते इति यः प्रवर्तते तस्यापि अतिशयफलदानार्थम् इदं भवति इत्यपि अयं विषयः गुरुवर्यैरुक्तः सोऽपि ग्राह्यो भवति इति कृत्वा समापयामः। यथामति विषयः वर्णितः एतावता प्रथमं सत्रं समापितं। तत्र वेदान्ते व्याकरणे न्याये वेदार्थे च विद्वद्भिः विचाराः कृताः। एतावता प्रथमं सत्रं सम्पन्नं भवति। द्वितीयसत्रस्य आरम्भः सार्धद्विवादने भवति। సభలో ఉన్న శ్రోతలకి విజ్ఞప్తి, ఈ 2 రోజుల వేదశాస్త్ర విద్వన్ మహాసభల్లో ఈరోజు ప్రాతకాలం వేదాంత శాస్త్రంలో, వ్యాకరణ శాస్త్రంలో, తర్కశాస్త్రంలో వేదార్థం సంబంధించిన విచారణ ఇవన్నీ సాగినాయి. ఇక్కడతో ఈ ప్రాతకాలిక సభ పూర్తయింది. మధ్యాహ్నం మళ్ళీ 2:30 గంటలకి మళ్ళీ సమావేశం అవుదాం. ఆధ్యాత్మికమైనటువంటి అనుష్ఠానాలు, అభ్యవహారాదులు తగ్గ ఏర్పాట్లన్నీ ఉన్నాయి. అందరికీ ఏర్పాట్లు ఇక్కడ చేశామని కార్యకర్తలు చెప్పమన్నారు. మా శ్రీరామ్ గారు దృష్టితోటే చెప్తున్నారు. వారి మనసులో ఉండే భావం అందరూ ఇక్కడ వచ్చిన విద్వాంసులు అందరూ వారి ఆతిథ్యం తీసుకుని గణపతి శాస్త్రి గారి ఆశీస్సుల్ని మనం పొంది కార్యకర్తలకి ఆనందాన్ని చేకూర్చవలసిందిగా వారి తరఫున నేను విజ్ఞప్తి చేస్తున్నాను. ఈ సభలో పాల్గొన్న విద్వాంసులందరికీ హృదయపూర్వకమైన అభినందనాలు చెబుతూ మధ్యాహ్నం కూడా అందరి విద్వాంసులు ఈ సభలో పాల్గొని సభకి శోభని చేకూర్చవలసిందిగా కోరుతున్నాం. శ్రోతలందరూ కూడా మధ్యాహ్నం సభకి తత్ర యదుష్టమైన స్వర్గకామాయ చేత అగ్నిహోత్రం జహోతి ఇత్యాది స్థలేషు తత్వే అనంతరం భేదకః ధాతుః భవతి ఇది అనంతరం ఇదానీం సోమేన చేత
अथवा आज्येन जुहोति इत्यादिषु वाक्येषु विधीयमानाः पदार्थाः ये वर्तन्ते ते अथवा वाक्ये श्रूयन्ते ये पदार्थाः ते सर्वेपि अपूर्वोत्पादकाः न वा इति प्रथमतः उत्सूत्रप्रतिपदाकरणे अयं विषयः विचारितः। अपूर्वमिति चेत् कल्पनीयं, यत् कल्पनीयं तद् एकं चेत् लाघवं भवति। बहुभिः वाक्ये स्थितैः पदैः पदार्थैश्च एकैकम् अपूर्वं च इति न वक्तव्यं, पदैः पदार्थभूतैरेव इत्येवं वक्तव्यं। सर्वैः पदार्थैः एकैकम् अपूर्वम् इति चेत् बहूनि अपूर्वाणि उत्पादनीयानि भवन्ति इति कृत्वा लाघवाय तद् धात्वर्थो वा भवतु उपपदं वा भवतु यत्किमपि एकमेव अपूर्वजनकं भवति, तावता अस्माकं कल्पनं पर्याप्तं भवति इति कृत्वा एकस्यैव कल्पनाय एकमेव पदम् उपयुज्यते, न तु सर्वाणि पदानि इति प्रतिपदाधिकरणे निरूपितम्। एतत् केवलं युक्त्यनुसारेण लिखितमेतत्। तर्हि कः धातुर्वा अहोस्यत् उपपदं वा कस्य भेदकत्वम् इति जिज्ञासायां धातुः प्रत्ययेन सह एकपदत्वेन श्रूयत इति श्रुतिबलात् धात्वर्थस्यैव करणत्वम् भावनाभेदकत्वम् इति धातुभेदे अपूर्वं भिद्यते इति कृत्वा धातुः अनुरञ्जको भवति इत्येवं क्रमेण तत्र निर्वाहः कृतः। तथा सति उपोद्घातप्रसङ्गानुप्रसक्ततया अनेकानि अधिकरणानि उक्तानि, तेन प्रथमः पादः पूर्णः। इदानीं द्वितीयपादे योऽयं धातुभेदे सति भावनाभेदः भवति इति प्रथमाधिकरणे सिद्धान्तराधिकरणे कृत्वा तत्र व्यवस्थापितं पूर्वाधिकरणबलेन। तत्र उदाहरणं किं समिधोयति इत्यादौ यथा यजतिशब्दस्य पञ्चवारम् आवर्तिर्दृश्यते इति कृत्वा प्रत्यभिज्ञापनात् पूर्व एव धातुः अत्र वर्तते इति कृत्वा तादृशेषु स्थलेषु एक एव धातुः इति कृत्वा एकमेव कर्म स्यान्नाम। परन्तु यत्र ददाति यजति जुहोति इत्यादिषु स्थलेषु भेदः वर्तते। कुतो वा एतत्रैनेव उदाहरणं भाष्यकारायण इति चेदपि तत्रापि अयं विशेषः प्रतिपादितः वार्तिककारैः। यजति ददाति जुहोतिषु स्वस्वत्वत्यागस्य समानांशतया वर्तमानत्वात् उत्तरांशस्य भेदे सत्यपि केवलं त्याग एव वा परस्वत्ता पराधीनकरणं वा इत्यादिषु भेदेषु सत्स्वपि अत्र तावन्मात्रेणापि भेदसिद्ध्यति इति उदाहरणं भाष्यकारैः स्वस्वत्वत्यागांश समानः ददाति जुहोति यजतिषु। तथापि उत्तरभागः भिद्यते किल अर्थरूपे, तथा तावन्मात्रेणापि भेदः वर्तते एव वर्तते इति प्रतिपादनाय एतानि त्रीणि उदाहृतानि पदानि इति। वस्तुतः तस्य प्रोक्षति जुहोति अवहन्ति इत्यादि सर्वाण्यपि स्पृशति इत्यादि सर्वाण्यपि उदाहर्तव्यान्येव। धातुभेदसत्त्वे भावनाभेदः तेन अपूर्वभेदः इति कर्मभेदः सिद्ध्यति इति शब्दान्तराधिकरणे पूर्वमुदाहृतम्। इदानीं किमायातं तस्य विरुद्धतया एकस्यैव धातोः